भारतीयगौरवगाथा वर्षारात्रौ स्नातकत्वप्राप्तिः। तात आर्याः अन्यदेशात् आगत्य भारतम् आक्रान्तवन्तः इत्येतत् मिथ्या इति प्रमाणीक्रियताम् इति एषा मां सानुरोधं वदन्ती अस्ति। सन्दीपः भगिन्या चेमेल्या सह देवनाथस्य प्रकोष्ठं प्रविशन् उक्तवान्। देवनाथवर्यः सकृत्तौ दृष्ट्वा पुरतः स्थितं पठ्यमानं पुस्तकं पिहितवान्। सन्दीप, भवती कोनेलुलुतः मेडगास्करतः वा न आगता एतद् गृहम् इत्येतत् प्रमाणीक्रियताम् इति भवान् चिमेलीं वदतु तावत्। देवनाथवर्यः आकथयत्। अहं तु एतस्मिन् एव गृहे जाता, अत्रैव प्रवृद्धा च। अहम् एतद् गृहीया एव, चमेली उक्तवती। युक्तमेतत्। भवती एतद् गृहवासी न, होनेलुलुतः मेणगास्करतः वा आगता इति यदि उच्यते तर्हि मया तत् प्रमाणीकरणीयं भवेत्। भारतीयानाम् अपि एषा एव कथा। ते आबहोः कालात् अत्रैव आसन्। हिमालयस्य अपरपार्श्वतः ते आगताः इति वक्तुं नास्ति किमपि प्रमाणम्। तेषां प्राचीनसाहित्ये वेदे यश्च शिश्वस्यैव प्राचीनतमसाहित्यत्वेन परिगणयते, तत्र एकवारम् अपि उल्लेखः नाप्राप्यते यत् ते कुत्रचित् स्थितं गृहं परित्यज्य अत्र आगताः इति। किञ्चन आख्यानं, काचित् परम्परा, ऐतिहासिकघटना काचित् वा अन्यप्रदेशतः तेषाम् आगमनं प्रमाणीकरोति। प्राप्त्युत ते अत्रत्याः इत्येतम् अंशं प्रमाणयितुं सन्ति अनेकानि प्रमाणानि। इतः गताः ते अन्यदेशेषु स्वसंस्कृतेः धर्मस्य प्रभावं जनितवन्तः इत्यत्रापि प्रमाणानि लभ्यन्ते। देवनाथवर्यः अवदत्। तात, एवं तर्हि आर्याः अन्यदेशतः आगताः इत्येतस्य वादस्य महत् बलं कथं वा लब्धम्? चमेली उक्तवती। अस्मान् शासितवन्तः आङ्ग्लेयाः एतं सिद्धान्तं प्रसारितवन्तः। स्वस्य आगमनं समर्थयन्तः ते अत्रत्याः भवन्तः अपि अन्यदेशतः आगताः इति बोधितवन्तः। दौर्भाग्यस्य विषयः नाम अस्मद्देशीयाः इतिहासकाराः एतं सिद्धान्तं कदापि न खण्डितवन्तः इति उक्तवान् देवनाथवर्यः। मित्रैः आहूतः सन्दीपः ततः निर्गतवान्। तस्य विद्यालये वार्षिकोत्सवस्य सन्नाहः प्रचलति स्म। अध्यापकैः छात्रैः च सम्भूय गोष्ठ्यां करणीयानां कार्याणां विभागनिर्वहणादिनिमित्तं योजना करणीया आसीत्। तात, ह्यः भवान् सन्दीपं नचिकेतसः कथां श्रावितवान् इति श्रुतम्। सः महता गर्वेण मां तां कथां श्रावितवान्। तादृशीम् एव एकां कथां माम् अपि श्रावयतु भवान् अद्य। तस्य प्रत्यागमनस्य अनन्तरम् अहम् अपि तं तां कथां श्रावयिष्यामि गर्वेण इति उक्तवती चमेली। अस्तु तावत्। प्राचीनकाले गुरुशिष्यसम्बन्धः कीदृशः भवति स्म इत्येतस्य निरूपकां कथां श्रावयिष्यामि। वस्तुतः एतत् कथामात्रं न, अपि तु वास्तविकी घटना। यस्य जीवनकथाम् अहं श्रावयामि सः अग्रिमे काले महर्षिः जातः। एतावत् उक्त्वा देवनाथवर्यः कथाम् आरब्धवान्। धौम्यो नाम कश्चन ऋषिः आसीत्। पर्वतप्रदेशे आसीत् तदीयं गुरुकुलम्। तत्र अध्ययनं कर्तुं विभिन्नदेशेभ्यः छात्राः आगच्छन्ति स्म। प्रशस्ते परिसरे वसन्तः ते प्रकृतिजीवनस्य रसम् आस्वादयन्तः तत्र अध्ययननिरताः भवन्ति स्म। गुरोः वासस्थानम् एव गुरुकुलम् इति उच्यते। तच्च स्थलम् आश्रमपदेनापि निर्दिश्यते। आश्रमस्य गुरुकुलस्य चापि प्रमुखः भवति स्म गुरुः एव।
छात्राः यथा तथैव केवलयोगशास्त्रस्य अध्ययनार्थम् अपि केचन आश्रमे निवसन्ति स्म। चमेली मध्ये पृष्टवती। तात, योगः नाम कः? तद्विषये विवरणं ज्ञातुम् इच्छामि अहम्। किन्तु तत् अनन्तरं भवतु। सन्दीपस्य प्रत्यागमनात् पूर्वं कथां समग्रतया श्रोतुम् इच्छामि अहम् इति उक्तवती चमेली। तदा देवनाथः हासन् अवदत्, अस्तु तावत्। भवत्याः अग्रजस्य प्रत्यागमनस्य अनन्तरम् एव योगविषये वदिष्यामि। प्रकृतं कथाम् अनुवर्तयाम तावत्। भौम्यस्य आश्रमात् अनतिदूरे काचित् निर्झरी आसीत्। तस्याः जलम् उपयुज्य आश्रमवासिनः छात्राः च कृषिं कुर्वन्ति स्म। कस्मिंश्चित् दिने महती वृष्टिः आरब्धा। द्वितीये दिने रात्रिपर्यन्तम् अपि सा नास्थगिता। तदा आचार्यः धौम्यः चिन्तामिश्रितस्वरेण अवदत्, निर्झर्याः जलं बन्धस्य ऊर्ध्वभागं स्पृष्टवत् स्यात् तर्हि अस्माकं कृषिः जले निमग्ना भवेत्। गुरुकुलस्य छात्रेषु आरुणिः अधिकबुद्धिमान्, गुरोः विश्वासपात्रं च आसीत्। शास्त्रप्रयोगक्षेत्रे सः पूर्णज्ञानं सम्पादितवान् आसीत्। सर्वाणि दर्शनानि अपि अधीतानि आसन् तेन। योगशास्त्रे अपि नैपुण्यं प्राप्तवान् आसीत् सः। तथापि गुरुकुलतः निर्गमनार्थं गुरोः अनुज्ञा न प्राप्ता आसीत् तेन। आचार्यस्य चिन्ताविषयः यदा ज्ञातः तदा आरुणिः क्षेत्रदर्शनार्थं ततः निर्गतवान्। वृष्टिः किञ्चिदिव क्षीणा आसीत् तदा। पुनः पुनः स्फुरन्त्याः तडितः प्रकाशस्य साहाय्येन सः मार्गम् अभिजानन् अग्रे गतवान्। एकत्र बन्धः शिथिलतां गतः आसीत्। ततः निर्गतं जलं क्षेत्रं प्रविशत् आसीत्। आरुणिः मृत्तिकां पातयन् बन्धं समीकर्तुं प्रयत्नं कृतवान्। किन्तु हा हन्त, सः असफलः जातः। तेन पात्यमानं मृत्तिकाम् अपि आत्मना सह वहत् जलं क्षणे क्षणे वेगं वर्धयति स्म। आश्रमस्य अन्यजनान् आनीय बन्धं समीकर्तुं शक्यम् आसीत्, किन्तु तदर्थं समयः अपर्याप्तः। एकैकः क्षणम् अपि नितरां महत्पूर्णः आसीत् तदा। क्षणकालम् अरुणिः नेत्रे निमील्य एकाग्रचित्ततया चिन्तनं कृतवान्। अग्रे यत् करणीयं तद्विषये निर्णयः कृतः तेन। बन्धः यत्र भग्नः आसीत् तत्र सः शयितवान्। अनन्तरकाले वृष्टिः यद्यपि अनुवृत्ता, तथापि जलपूरतः क्षेत्रं रक्षितम् अभवत्। वृष्टिकारणतः शैत्यकारणतः च अरुणेः शरीरं जडवत् जातम्। सः अचेतनः जातः। उषः कालः अतीतः चेदपि अरुणिः यदा न प्रत्यागतः तदा धौम्यः शिष्यगणेन सह क्षेत्रं गतवान्। जलबन्धमध्ये अचेतनावस्थायां स्थितः अरुणिः तैः दृष्टः। एतद्दृष्ट्वा सर्वे आश्चर्येण स्तब्धाः जाताः। शिष्याः केचन तम् उन्नीय आश्रमम् आनीय प्रथमोपचारं कृतवन्तः। अन्ये केचन मृत्तिकया बन्धं समीकृतवन्तः। यदा आरुणिः सचेतनः जातः तदा आचार्यः धौम्यः अवदत्, वत्स, भवतः अध्ययनकालः समाप्तः। अद्य भवान् विशिष्टरीत्या स्नातकोपाधिं प्राप्तवान् अस्ति इति। आरुणिः उत्थाय आचार्यं कृतज्ञताभावेन नमस्कृतवान्। अहो, अपूर्वः व्यवहारः आरुणेः इति आश्चर्येण उक्तवती चमेली। भवत्यै कथा अरोचत यत् तत्तु महते सन्तोषाय। आरुणिः स्नातकपदवीं प्राप्तुं मौखिकोत्तराणि न दत्तवान्। प्रत्युत स्वव्यवहारेण उत्तरं दत्त्वा सः उत्तीर्णतां प्राप्तवान्।
सः विद्वान् सन् अपि विनम्रः आसीत्। आवश्यकतायां सत्यां शारीरिकश्रमं वोढुं सिद्धः आसीत् एव सः। क्षेत्ररक्षणं तस्य लक्ष्यम् आसीत्। लक्ष्यसिद्धये सः सङ्कल्पदृढतां प्रदर्शितवान्। योग्यं शिक्षणम् आदर्शवादितां यथार्थवादितां च बोधयति। अहङ्कारपरित्यागं बोधयत् तत् त्यागसमर्पणभावम् अस्मासु जागरयति। अरुणेः व्यवहारः सहजः अकृत्रिमः च आसीत्। ततः ज्ञायते यत् पूर्वोक्ताः सर्वे उदात्तगुणाः आरुणेः व्यवहारे ओतप्रोततया समवेताः आसन् इति। आरुणेः व्यवहारस्य विश्लेषणं कुर्वन् उक्तवान् देवनाथवर्यः। तात धन्यवादाः भवते। अद्य अहम् अग्रजम् एतां कथां श्रावयितुम् अर्हामि इति आनन्देन उक्तवती चमेली। किं सन्दीपश्रावणोद्देशमात्रेण मया एषा कथा कथिता? आरुणेः जीवने दृष्टान् गुणान् स्वव्यवहारे आनेतुं किं प्रयत्नः न क्रियते? अवश्यं करोमि तात। उपकृतास्मि।